नमो नमः। मणिका संस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं तृतीयाभ्यासस्य ग-भागं पठामः। अस्मिन् भागे वयं कर्मधारयसमासं पठामः। कर्मधारयः समासः कः उच्यते? समानाधिकरणः कर्मधारयः, अर्थात् यस्य समासस्य विग्रहवाक्ये पूर्वपदम् उत्तरपदं च समानविभक्तियुक्तं भवति, सः समासः कर्मधारयः इति उच्यते। यथा नीलः मेघः इति विग्रहवाक्यं वर्तते। अत्र पूर्वपदं नीलः इति, उत्तरपदं च मेघः इति वर्तते। अनयोः द्वयोः पदयोः प्रथमा विभक्तिः वर्तते। अतः अत्र कर्मधारयः समासः भवति। अस्य समस्तपदं वर्तते नीलमेघः इति। एवमेव शीतम् उष्णं शीतोष्णम् इति। मित्राणि, अधुना अधोलिखितं संवादं पठामः। इदानीं वयं क्रीडिष्यामः। वर्गत्रये कार्यं भविष्यति। भासवर्गः, कालिदासवर्गः, व्यासवर्गः। भासवर्गः एकं शब्दं वदिष्यति। कालिदासवर्गः तस्मात् पूर्वं विशेषणं योजयिष्यति। व्यासवर्गः समस्तपदनिर्माणं करिष्यति। आचार्ये वयं सज्जाः। गगनं नीलं गगनं नीलगगनं। काष्ठानि शुष्कानि काष्ठानि शुष्ककाष्ठानि। भोजनम् अमृतमयं भोजनम् अमृतमय भोजनम्। ज्ञानी महान् ज्ञानी महाज्ञानी। सर्वैः शुद्धम् उक्तम्। किं भवन्तः जानन्ति यत् एतानि सर्वाणि उदाहरणानि कस्य समासस्य सन्ति? आम्, एतानि उदाहरणानि कर्मधारयसमासस्य सन्ति। कर्मधारयसमासे पूर्वपदम् उत्तरपदं च समानविभक्तियुक्तं भवति। समस्तपदक्रियायां पूर्वपदं विभक्तिरहितं भवति, उत्तरपदं च तथैव तिष्ठति। उदाहरणं यथा नीलगगनं, शुष्ककाष्ठानि, अमृतमयभोजनं, महाज्ञानी इत्येतेषु उदाहरणेषु पूर्वपदं विशेषणम् अस्ति। अतः एषः समासः विशेषणपूर्वपदकर्मधारयः इति कथ्यते। विशेषणं नाम नील, पीत, उन्नत, श्रान्त, महत्, स्थूल, स्वच्छ, शीतल, कोमल, पवित्र इत्यादीनि। मित्राणि, अधुना एतानि उदाहरणानि पश्यामः। अत्र समस्तपदानि प्रदत्तानि सन्ति। एतेषां विग्रहं कुर्मः। अस्माभिः अवधातव्यं यत् कर्मधारयसमासस्य पूर्वपदम् उत्तरपदं च सर्वदा प्रथमाविभक्तियुक्तं भवति इति स्मरणे भवतु। अपि च पूर्वं विशेषणं भवति। अत्र यत् लिङ्गं, यत् वचनं, या च विभक्तिः उत्तरपदस्य वर्तते, तत् लिङ्गं, तत् वचनं, सा च विभक्तिः पूर्वपदस्य अपि भवति। महत् शब्दस्य स्थाने महा इति भवति। यथा महावीरः इति समस्तपदं वर्तते। अस्य विग्रहः भवति महान् वीरः इति। अत्र वीरः इति उत्तरपदं वर्तते। अस्मिन् पुल्लिङ्गः
प्रथमा विभक्तिः एकवचनं च वर्तते। अतः महान् इति पूर्वपदे अपि पुल्लिङ्गः प्रथमा विभक्तिः एकवचनं च वर्तते। अत्र महत् शब्दस्य प्रयोगः अस्ति। अतः महत् स्थाने महा भवति। एवमेव अन्यत्र अपि अस्माभिः अनुसरणीयम्। अग्रिमे श्रान्तपथिकः इति समस्तपदं वर्तते। अस्य विग्रहवाक्यं किं भवति? अस्य विग्रहवाक्यं श्रान्तः पथिकः इति। अत्र विशेषणं किं वर्तते? अत्र श्रान्तः इति विशेषणं वर्तते। महात्मा इति अग्रिमं समस्तपदं वर्तते। अस्य विग्रहवाक्यं किं भवति? अस्य विग्रहवाक्यं महान् आत्मा इति। महान् इति विशेषणं महत् शब्दस्य पुल्लिङ्गरूपं वर्तते। अतः महत् स्थाने महा भवति। स्वच्छजलम् इति समस्तपदं वर्तते। अस्य विग्रहवाक्यं किं भवति? अस्य विग्रहवाक्यं स्वच्छं जलम् इति। अत्र विशेषणं वर्तते स्वच्छम् इति। अग्रे उन्नतप्रासादः इति समस्तपदं वर्तते। अस्य विग्रहवाक्यं किं भवति? अस्य विग्रहवाक्यं उन्नतः प्रासादः इति। अत्र विशेषणं किं वर्तते? अत्र विशेषणं उन्नतः इति वर्तते। अग्रिमं समस्तपदं वर्तते शीतलसलिलम् इति। अस्य विग्रहवाक्यं किं भवति? अस्य विग्रहवाक्यं शीतलं सलिलम् इति। अत्र विशेषणं वर्तते शीतलम् इति। एतेषु उदाहरणेषु विशेषणं पूर्वपदे वर्तते। अतः अत्र विशेषणपूर्वपदकर्मधारयसमासः वर्तते। मित्राणि, अत्र विग्रहवाक्यानि प्रदत्तानि सन्ति। एतेषां समस्तपदानि अधुना रचयामः। अस्माभिः ध्यातव्यं यत् यदा समस्तपदं कुर्मः तदा पूर्वपदस्य विभक्तेः लोपः भवति, उत्तरपदं तथैव तिष्ठति इति। समासे सन्धेः अवसरः अस्ति चेत् सन्धिः अवश्यमेव करणीयः इति। समासे महत् स्थाने महा इति भवति इति। उदाहरणं यथा महान् पुरुषः इति विग्रहवाक्यं वर्तते। महान् इति पदं महत् शब्दस्य अस्ति। अस्माभिः पूर्वम् उक्तं खलु महत् स्थाने महा इति भवति। अतः अस्य समस्तपदं भवति महापुरुषः इति। पवित्रं मनः इति द्वितीयं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति पवित्रमनः इति। विस्तृता नाटिका इति तृतीयं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति विस्तृतनाटिका इति। पुष्पितः वृक्षः इति चतुर्थं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं पुष्पितवृक्षः इति। पञ्चमं विग्रहवाक्यं वर्तते विकसितानि पुष्पाणि इति। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति विकसितपुष्पाणि इति। अधुना एकं संवादं पश्यामः। अधुना वयम् उपमेय उपमानयोः संयोजनं करिष्यामः। पुनः वर्गेषु उपमेयम् उपमानं समस्तपदं च वदामः। उपमानस्य अग्रे इव योजनीयम्। उपमानम् इत्युक्ते किम्? उपमानं वस्तुद्वये कस्य अपि एकस्य वस्तुनः येन वस्तुना सह तुलना क्रियते तत् वस्तु
उपमानं भवति। उपमानवस्तुनः पश्चात् इव इति भवति। यथा कमलम् इव नयनम् इति। अत्र कमलं नयनम् इति वस्तुद्वयं वर्तते। अत्र नयनस्य कमलेन सह तुलना कृता अस्ति। अतः कमलम् इति पदम् उपमानं वर्तते। पश्यन्तु, अस्मात् परम् इव इति शब्दः अपि वर्तते। उपमेयम् इत्युक्ते किम्? उपमेयम् वस्तुद्वये यस्य वस्तुनः तुलना क्रियते तत् वस्तु उपमेयं भवति। यथा कमलम् इव नयनम् इति। अस्मिन् वाक्ये नयनस्य तुलना कमलेन सह क्रियते। अतः नयनम् इति उपमेयं वर्तते। अधुना वयं वर्गेषु उपमेयम् उपमानं समस्तपदं च वदामः। मुखम् कमलम् इव। मुखकमलम्। पुरुषः सिंहः इव। पुरुषसिंहः। लोचनम् राजीवः इव। राजीवलोचनम्। कोमलम् कुसुमम् इव। कुसुमकोमलम्। पुरुषः ऋषभः इव। पुरुषऋषभः। अस्माभिः ध्यातव्यम् यत् समासे सन्धेः अवसरः अस्ति चेत् सन्धिः अवश्यमेव करणीयः इति। मित्राणि, अधुना अधोलिखितविग्रहाणां स्थाने समस्तपदानि लिखामः। अत्र विग्रहवाक्यानि दत्तानि सन्ति। तेषां समस्तपदानि लिखामः। अस्माभिः ध्यातव्यम् यत् समस्तपदे इव इति शब्दस्य पूर्वपदस्य विभक्तेः च लोपः भवति। समस्तपदे उत्तरपदस्य विभक्तिवचनं तथैव तिष्ठति इति। यथा कमलम् इव नयनम् इति विग्रहवाक्यं वर्तते। अत्र पूर्वपदं वर्तते कमलम्। अस्य विभक्तेः इव शब्दस्य च लोपं कृत्वा समस्तपदं भवति कमलनयनम् इति। एवमेव अन्येषु समस्तपदेषु अपि भवति। पर्वतः इव उन्नतः इति विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति पर्वतोन्नतः इति। पर्वतोन्नतः इति पदे कः सन्धिः वर्तते? अत्र गुणसन्धिः वर्तते। अकार उकारयोः स्थाने ओकारः जातः अस्ति। उत्पलम् इव कमलम् इति द्वितीयं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं वर्तते उत्पलकमलम् इति। पुत्रः इव नकुलः इति तृतीयं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं पुत्रनकुलः इति। सलिलम् इव शीतलम् इति अन्तिमं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति सलिलशीतलम् इति। मित्राणि, उपरि उक्तेषु उदाहरणेषु उपमानं पूर्वपदे वर्तते। अतः अस्य नाम उपमानपूर्वपदः कर्मधारयः इति वर्तते। अधुना एतानि उदाहरणानि पश्यामः। एतानि उदाहरणानि उपमानोत्तरपदस्य वर्तते। यथा सुभाषितं रत्नम् इव इति विग्रहवाक्यं वर्तते। अस्मिन् विग्रहवाक्ये उपमानं किं वर्तते? अस्मिन् विग्रहवाक्ये उपमानं
रत्नम् इति वर्तते। रत्नम् इति उपमानम् उत्तरपदे वर्तते खलु, अतः अस्य नाम उपमानोत्तरपदः कर्मधारयः इति वर्तते। अस्य समस्तपदं भवति सुभाषितरत्नम् इति। परन्तु उपरि पठितेषु वाक्येषु उपमानं पूर्वपदे आसीत्, अतः तस्य नाम उपमानपूर्वपदः कर्मधारयः वर्तते। मुखं चन्द्रः इव इति अग्रिमं विग्रहवाक्यम्। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति मुखचन्द्रः। हिमकणं मौक्तिकम् इव इति अग्रिमं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति हिमकणमौक्तिकम्। गीता अमृतम् इव इति अन्तिमं विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति गीतामृतम्। मित्राणि, अस्मिन् पाठे अस्माभिः अधीतं यत् कर्मधारयसमासस्य विग्रहवाक्ये पूर्वपदम् उत्तरपदं च समानविभक्तियुक्तं भवति। अर्थात् पूर्वपदे या विभक्तिः भवति सा उत्तरपदे अपि भवति। यथा नीलं गगनम् इति। कर्मधारयसमासस्य समस्तपदक्रियायां पूर्वपदं विभक्तिरहितं भवति। यथा नीलगगनम् इति। कर्मधारयसमासः विशेषणपूर्वपदः, उपमानपूर्वपदः, उपमानोत्तरपदः च वर्तते। विशेषणपूर्वपदकर्मधारयसमासे पूर्वपदं विशेषणं भवति। यथा नीलः मेघः, नीलमेघः इति। नीलः इति विशेषणं वर्तते। उपमानपूर्वपदकर्मधारयसमासे पूर्वपदम् उपमानं भवति। यथा कमलम् इव नयनं, कमलनयनम् इति। अत्र कमलम् इति उपमानं पूर्वपदे वर्तते। उपमानोत्तरपदकर्मधारयसमासे उपमानम् उत्तरपदे भवति। यथा मुखं चन्द्रः इव मुखचन्द्रः। अत्र चन्द्रः इति उपमानम् उत्तरपदे वर्तते। मित्राणि, अनेन सह तृतीयाध्यायस्य ग-भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।